श्रीमद् वाल्मीकि रामायणं बालकाण्डम् एकविंशः सर्गः। विश्वामित्र दशरथ संवादः दशरथस्य वसिष्ठ कृतोपदेशश्च। तच्छ्रुत्वा वचनं तस्य स्नेहपर्याकुलाक्षरं समन्युः कौशिको वाक्यं प्रत्युवाच महीपतिं। पूर्वमर्थं प्रतिश्रुत्य प्रतिज्ञां हातुमिच्छसि राघवानामयुक्तोऽयं कुलस्यास्य विपर्ययः। यदि तं ते क्षमं राजन् गमिष्यामि यथा गतं मिथ्या प्रतिज्ञः काकुत्स्थ सुखी भव सुहृद्भृतः। तस्य रोषपरीतस्य विश्वामित्रस्य धीमतः चचाल वसुधा कृत्स्ना देवानां च भयं महत्। त्रस्तरूपं तु विज्ञाय जगत् सर्वं महान् ऋषिः नृपतिं श्रुवतो धीरो वसिष्ठो वाक्यमब्रवीत्। इक्ष्वाकूनां कुले जातः साक्षात् धर्मैवापरः धृतिमान् श्रुवतः श्रीमान् धर्मं हातुमर्हसि। त्रिषु लोकेषु विख्यातो धर्मात्मा इति राघवः स्वधर्मं प्रतिपद्यस्व नाधर्म वोढुमर्हसि। प्रतिश्रुत्य करिष्येति उक्तं वाक्यमकुर्वतः इष्टापूर्त वधो भूयान् तस्माद्रामं विसर्जय। कृतास्रन्वा नैनं शक्ष्यन्ति राक्षसाः गुप्तं कुशिकपुत्रेण ज्वलनेनामृतं यथा। एष विग्रहबान्धवे बान्धमे एष वीर्यवताम्बरः एष विद्याधिको लोके तपसश्च परायणम्। एषोऽस्रान् विविधान् वेत्ति त्रैलोक्ये सचराचरे नैनमन्यः पुमान् वेत्ति न च वेत्स्यन्ति केचन। न देवा नर्षयः केचिन्नामरो न च राक्षसाः गन्धर्वयक्षप्रवरात् सङ्किन्नरमहोरगाः। सर्वास्त्राणि कृशाश्वस्य पुत्रा परमधार्मिकाः कौशिकाय पुरा दत्ता यदा राज्यं प्रशासति। तेऽपि पुत्रा कृशाश्वस्य प्रजापतिसुतासुताः नैकरूपा महावीर्या दीप्तिमन्तो जयावहाः। जया च सुप्रभा चैव दक्षकन्येषु मध्यमे तेषु तेस्राणि शस्त्राणि शतं परम भास्वरम्। पञ्चाशतं सुतान् लेभे जया लब्धवरावरान् वदाया सुरसैन्यानामप्रमेयान् रूपिणः। सुप्रभाजनयच्छापि पुत्रान् पञ्चाशतं पुनः सुप्रभाजनयच्छापि पुत्रान् पञ्चाशतं पुनः संहारान्नाम दुर्धर्षान् दुराक्रामान् भलीयसः। तानि शास्त्राणि ते वेत्येष यथावत् कुशिकात्मजः। अपूर्वानां च जननि शक्तो भूयश्च धर्मवीत् तेनास्य मुनिमुख्यस्य धर्मज्ञस्य महात्मनः। न किञ्चित् अस्त्यविदितं भूतं भव्यं च राघव। एवं वीर्यो महातेजा विश्वामित्रो महायशाः एवं वीर्यो महातेजा विश्वामित्रो महायशाः। न रामगमने राजन् संशयं गन्तुमर्हसि तेषां निग्रहणे शक्तः स्वयं च कुशिकात्मजः। तव पुत्रहितार्थाय तव मुतेत्याभियाचते इति मुनिवचनात् प्रसन्नचित्तो रघुवृषभश्च सुमोदपार्थिवाग्रयः। गमनमभिरुरोच राघवस्य प्रति
यशाः प्रतितयशाः कुशिकात्मजाय बुद्धया इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे एकविंशः सर्गः।